यश्चतुर्वर्णाश्रमाश्रयः चतुर्विधा वचो ब्रूति परिब्रूति प्रवर्तकः चतुर्थी पूजना प्रीतश्चतुर्थी तिथि सम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चस्य पञ्चकृत्यकृत् पञ्चधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकारः पञ्चप्राणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठ षट्चक्रधाम षड्ग्रन्थिभेदकः षडध्वध्वान्तविध्वंसी षडङ्गुलमहाद्रदः षण्मुख षण्मुख भ्राता षट्शक्ति परिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः।